सुकृते विकृते बहुधा
न च किञ्चन काञ्चन मास्ति गुरो द्रुतमेव विधेहि कृपां सहजां भव शङ्कर देशिक मे शरणम् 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 ब्रह्ममुरारिसुराचितलिङ्गम् निर्मलभाषितशोभितलिङ्गम् जन्मज दुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवराचितलिङ्गम् कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गम् मणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गम् पङ्कजहारशुशोभितलिङ्गम् सञ्चितपापविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गम् भावय भक्तिभिरेव च लिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परमपदं परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते पद्मार्कम् गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे भूमौ स्फलितपादानां भूमिरेवावलम्बनम् त्वयि जातापराधानां त्वमेव शरणं शिवे शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति धनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संशुद्ध्यैनं भजति भसितो धूलनविधिम् अविद्यानामन्तः तिमिरविः
विद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति वरन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेख्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात् ते लब्ध्वा जगदिदमनङ्गो विजयते वनत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणां पाशं श्रुणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमधिदुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीं मणिमूलाधारे कमपि मणिपूरे उतवहम् स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयम् स्वमात्मानं कृत्वा स्वविशिकुलकुण्डे कुहरिणी श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाशत्रिवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललना यान्ति मनसा तपोभिर्दुष्टापामि गिरिशसायुज्यपदवी नरं
रसांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः रलद्वेणीबन्धाः कुचकलशविशस्त्रसिचयाः हठात्कृत्यर्काञ्च्यो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशत् विषमधिकपञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषाम् अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधनते मधुक्षीरद्राक्षा मधुरीनाघविमरिहयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामूर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्तस्य तस्य वनहरिणशालीननयना सहोर्वश्यावश्या कटिकठिनगीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदतो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकला ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्ती मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिविवयः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वलपृष्ठान् दृष्ट्या सुखयति सुधासारसिरया शशिवैश्वानरमयी विषन्नां शन्नाम् अप्युपरि कमलानां तव कला महापद्माटव्या मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीरा
प्रकटितमभूत् यदेतत्त्वद्रूपम् सकलमरुणाभं त्रिनयनम् कुचाभ्यामानम्रम् कुटिलशशिचूडालमकुटम् जगत्सूते दाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेत स्वमपि वपुलीशस्तिरयति सदा कुर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोर्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन् मुकुलितकरोतं समपुटाः विरिञ्चित् पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पम् सकलमपि मुद्रा विरचना गतित्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालं यक्ष्वेदं कबलितवतः कालकलना न शम्भो सन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविलः कठोरे कोटीरे सलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु रसभमपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः गृणिभिरणिमाद्याभिरपितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्धाग्निः विरचयति नीराजनविधिम् सकलमतिसन्धाय भुवनम् सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते
भगवति नवात्मानमनघम् अतः शेषी अयमुभयसाधारणतया स्थितः सम्बन्धो माम् समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन विवृषे तवाज्ञाचक्रस्थम् तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनाम विषये निरालौके लोके निवसति बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानं व्यवसिता ययोपाध्यायान्त्याः शशिकिरणसारूप्यसरणी विदूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलः संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयलिव तव स्वादिष्ठाने उदवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं तां च समयां यदा लोके लोकान् दहति महर्षि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तडित्वं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणतेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतप्तं त्रिभुवनम् सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननीमज्जगदिदम् गदैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटं ते हैमम् हिमगिरिसुते कीर्तयति यः सनीये यच्छाया जडसकलं चन्द्रशकलम् धनुःशौनासीरम् हिमजिननिवर्णादिदिशनाम् दुरोदुर्ध्वान्तं नः तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमदनवाटी विटपिना तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः शरणिरिवसीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलकबरी भारतिविरद्विषां वृन्दैः वन्दीकृतमिव नवीनार्ककिरणम्
सम्यग्द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः ध्रुवौ कुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये करकरगृहीतं प्रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिः नरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्या दिवसनिशयोरन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दैकरसिकम् कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शृङ्गाराज्ञा तरितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि ददति पुराङ्गे तुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवाकर्णा कृष्णस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र हृदयमिदमीशानदयिते पुनःस्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजसत्त्वं बिभ्रत्तमयिति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोनो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन वैशून्यचकिता निलीयन्ते तोये నియతమనిమేషాస్ఫలికా ఇది ఉంది కదా ఇక్కడ ఈ బటన్ ఇక్కడ ఈ షట్టర్ బటన్ ఉంది కదా కొడితే ఇక్కడ రికార్డ్ ఇక్కడ కొట్టగానే ఇది రెడ్ బటన్ నొక్కాలి ఇలా వస్తుంది రికార్డ్
రికార్డ్ అయింది. ఇది అలాగే ఇది జూమ్ నేను వస్తాను. తిరశ్చీనో యత్ర శ్రవణపదముల్లంఘ విలసన్నపాంగవ్యాసంగో దిశతి శరసంధాన దిశనా స్ఫురత్కంఠా భోగ ప్రతిఫలిత తాటంకయుగలం చతుశ్చక్రం మన్యే తవ ముఖమిదం మన్మథరథం యమారుహ్య గృహ్య చరణం మహావీరో మారః ప్రమథపతయే సజ్జితవతే సరస్వత్యా సూక్తిః అమృతలహరీ కౌశలహరీ త్రివంద్యా శర్వాణి శ్రవణచులుకాభ్యామవిరలం చమత్కారశ్లాఘా చలిత శిరసత్కుండలగణో జనత్కారైస్తారై ప్రతివచనమాచష్కలివతే సుహినగిరివంశధ్వజపటే త్వదీయో నేదీయః ఫలతు ఫలమస్మాకముచితం వహన్త్యంతర్ముక్తాః శిశిరకరనిశ్వాసగలితం సమృద్ధ్యాయత్తాసాం బహిరపి చ ముక్తామణిధరః ప్రవృత్త్యా రక్తాయాః తవ సుదతిదంతర్ఛదరుచే ప్రవర్ష్యే సాదృశ్యం జనయతు ఫలం విద్రుమలతా న బింబం తద్బింబ ప్రతిఫలన రాగాదరుణితం తులామధ్యారోఢుం కథమివ నలజ్జేత కలయా స్మితజ్యోత్స్నా జాలం తవ వదన చంద్రస్య పిబతాం చకోరాణామాసి అతిరసతయా చంచుజడిమా అతస్తే శీతాంశో అమృతలహరీ మాంగరుచయః పిబంతి స్వచ్ఛందం నిశి నిశిదృశం కాంచితధియా అవిశ్రాంతం పత్యుః గుణగణకథామ్రేడన జపా జపా పుష్పఛాయా తవ జనని జిహ్వా జయతి సా యదగ్రాసీనాయా స్ఫటికవిశదచ్చ విమయీ సరస్వత్యా మూర్తిః పరిణమతి మాణిక్యవపుషా రణే జిత్వా దైత్యాన్ అపహృతశిరస్త్రైకవచిభిః నివృత్తైశ్చండాంశ త్రిపురహర నిర్మాల్య విముఖైః విశాఖేంద్రోపేంద్రైః శశి విశద కర్పూర శకలా విలీయంతే మాతః తవ వదన తాంబూల కబలా విమంచా గాయంతి వివిధమపదానం పశుపతే త్వయారభ్యే వక్తుం చలిత శిరసా
पितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तम् द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वाला बलिविरवलीडेन वपुषा गभीरे
रक्तकवते असूयत्यत्यन्तं यदविहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्रस्खलनमतवैलक्ष्यनपितं ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किरीटितमीशानरिपुना इमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ दिशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं पापाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशति दयमानेन मनसा नखैर्नागस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानाम् असतैव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दं सौन्दर्यं प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवक शुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणः परिचयमिवारब्धु मनसः स्खलन्तस्ते
दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोवलजलवैरग्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौविध्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः